ఓం శ్రీమాత్రే నమ లక్ష్మీదేవిని మనం శ్రీ మహావిష్ణువు భార్యగా మరియు సంపద సంతోషం ఆరోగ్యం వైభవం మరియు శ్రేయస్సుకు ప్రతీకగా పూజిస్తాం లక్ష్మీదేవి యొక్క ఈ లక్ష్మీ అష్టోత్తర శతనామ స్తోత్రాన్ని పఠిస్తే శాంతి ఆరోగ్యం ఇస్తుంది మరియు ఆర్థిక స్థిరత్వం వైభవం పొందవచ్చు లక్ష్మీదేవిని పూజించడం వల్ల వ్యాపార అభివృద్ధి కలుగుతుంది వ్యక్తిగత ఎదుగుదలను ప్రోత్సహిస్తుంది లక్ష్మీ అనుగ్రహం వల్ల ఆరోగ్యం మరియు దీర్ఘాయుషుని పొందవచ్చు అలాంటి ఈ లక్ష్మీ స్తోత్రాన్ని నిత్యం పఠిస్తూ పూజ చేయడం వల్ల కొత్త ఆశలు మరియు ఆనందాన్ని నింపుతుంది శ్రీ మహావిష్ణువు లక్ష్మీదేవిల అనుగ్రహం ఎల్లప్పుడూ మీపై ఉంటుంది మీరు అన్నింట విజయాలే సాధిస్తారు ఓం దివ్యువాచ దీవ దీవ మహాదేవా త్రికాలజ్ఞ మహేశ్వర కరుణాకర దేవీశ భక్తానుగ్రహకారక అష్ట शतं लक्ष्म्यः श्रोतुमिच्छामि तत्त्वतः ईश्वर उवाच साधु साधुमहाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनम् सर्वधारिद्र्यशमनम् श्रवणाद्भुक्तिमुक्तिधम् राज्यवश्यकरं दिव्यम् गुह्यद्गुह्यतरं परम् दुर्लभं सर्वदेवानां चतुष्षष्टिकणास्पदम् पद्माधीनां वरां ताम्नां निधिनां नित्यदायकम् सदेव संसेव्य मणिमाध्यस्तसिद्धिधम् किमित्रा बहुनोक्तेन देवी प्रत्यक्षधायकम् तव प्रीत्याघ्यवक्ष्यामि समाहितमनाशृणो लक्ष्मीस्तु देवता क्लीं बीजपदमित्युक्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासः करण्यासः स इत्यादिप्रकीर्तिता ध्यानं वन्दे पद्मकरां प्रसन्नवदनाम् सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितम् भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेविताम् पार्श्वे पङ्कजशङ्कपद्मनिधिर् र्युक्तां सदा शक्तिभिः सरसिजनयनी सरोजहस्ते दवळतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां। श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहं स्वाधां सुधाम् धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं चादितिं धीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिम् अनघां हरिवल्लभाम् अशोकममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माखीं पद्मसुन्दरीम् पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभाम् नमामि चन्द्रवदनाम् चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपाम् इन्दिरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं शीवा सतीं विमलां विश्वजननीं तुष्टिं धारिध्यनाशिनीम् प्रीतिपुष्करिणीं शां तां शुक्लमाल्यां भरां श्रियम् भास्करीं बिल्वनिलयां वरारोहं यशस्विनीं वसुं धराम्बुदारां गां हरिणीं हेममालिनीं दनधान्यकरीं सिद्धिम् सोम्याम् शुभप्रदां नृपवेश्मघतानन्दां वरलक्ष्मीं वसुप्रदाम् शुभां हिरण्यप्राकारम् समुद्रतनयां जयाम् नमामि मङ्गलां देवीं विष्णुवक्षस्थलास्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणनमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपत्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकाम् त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाख्यलप्तविभव ब्रह्में द्रागङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णोरु कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी सततं नमतां शरण्ये त्रिकालं यो जपे षण्मासं विजितेन्द्रियः दारिद्र्याध्वंसनं कृत्वा सर्वमाप्नोत्ययत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं येन श्रियमवाप्नोति भृगुवारे शतं धीमान् पटेद्वत्सरमात्रकम् अष्टैश्वर्यमवाप्नोति कुबेरायिव भूतले दारिद्र्यमोचनं नाम स्तोत्रमम् पापरं शतं येन श्रियामवाप्नोति कोटिजन्मादरित्रतः भुक्त्वा तु विपुलान् भोगान् अन्ते सायुज्यमवाप्नुयात् प्रातःकाले पटे नित्यम् सर्वदुःखोपशान्तये पटं सुचिन्तये देवीं सर्व శ్రీ లక్ష్మీ స్తోమ స్తోత్రం సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి